अथ श्रीसूक्तं श्रीगणेशाय नमः। हरि ओं। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। त्वाम आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपहवये श्रीमार्देवीजुषतां। कास्मोऽस्मिता हिरण्यप्राकाराम् आर्द्राज्वलन्त्रे तृप्त्यां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं। श्रियं लोके देवजुष्टामुदारां। त्वां पद्मिनीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां तां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपेतु मां देवसखा कीर्तिश्च मनिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं हृदिं ददातु मे। क्षुप्तिपाशामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धि च सर्वानिर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं। मनसः काममाकुतिं वाचा सत्यमसि मयि। वशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासे मे कुले मातरं पद्ममालिनीम्। आपः स्रजन्तु स्निग्धानि चिक्लितवसमे गृहे। नीचदेवीं मातरं श्रियं वासे मे कुले। आर्द्रायः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। त्वाम आवह जातवेदो लक्ष्मीमणपगामिनीं। यस्यां हिरण्यं प्रभुतं गावो दाश्वश्वानं विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहम्। सूक्तं पञ्चदशर्चं सिकामः सततं जपेत्। फलश्रुति। पद्मानने पद्मौरु पद्माक्षि पद्मसम्भवे। तन्मे भजसि पद्माक्षि येन सौख्यं लभाभ्यहम्। अश्वदाये गोदाये धनदाये महाधने। धनं मे लभतां देवी सर्वकामाश्च देहि मे। पद्मानने पद्मवे पद्मपत्रे पद्मप्रिये पद्मदलायताक्षि। विश्वप्रिये विश्वमननुकूले त्वत्पाद पद्ममयि सन्निधस्तं। पुत्रं पौत्रं धनं धान्यं हस्तश्वादिगवेरथम्। प्रजानां भवसि माताम् आयुष्मन्तं करोतु मे। धनम् अग्निर्धनं वायुर्धनं सूर्यं धनं वसुः। धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे। वेणतेय सोमं पिबं सोमं पिबतु वृत्रः। सोमं धनस्सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न तमात्सह्यं न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। सरसिजनिलये सरोजहस्ते धवलान्तराशुकगन्धमाल्यशोभे। भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसिद्धमह्यम्। विष्णुपत्नीं क्षमा देवी माधवीं माधवप्रियां। लक्ष्मीप्रियसखी देवी नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीवर्चस्मायुष्यम् आरोग्यं विधातु शोभमानं महीयते। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। इति श्रीसूक्तम्।